श्रीशुक उवाच स्वानं विभीषण चक्रे कौसलेन्द्रानुमोदितः पितृमेध विधानेन यदुक्तं सांपरायिकं ततो ददर्श भगवान् शोकवनिकाश्रमे क्षमामां स्वरविरह व्याधि शिंशपामूलमास्थितां रामः प्रियतमां भार्यां दीनां भिक्षान्वकम्पत आत्मसन्दर्शनाह्लाद विकसन्मुखपङ्कजाम् आरोप्यारुरुहेयानं भ्रातृभ्यां हनुमद्युतुः विभीषणाय भगवान् दत्त्वा रक्षो गणेशताम् लङ्कामायुश्च कल्पान्तं ययोच्छिन्नव्रतः पुरीम् अवकीर्यमाणः कुसुमैर्लोकपालार्पितः पथि उपगीयमानचरितः शतधृत्यादिभिर्मुदा गोमूत्रयावकं श्रुत्वा भ्रातरं वल्कलाम्बरं महाकारुणिकोतप्यज्जटिलं स्थण्डिलेशयं भरतः प्राप्तमाकर्ण्या पौरामात्म्यपुरोहिते पादुके शिरसि न्यस्य रामं प्रत्युद्यतोऽग्रजं नन्दिग्रामात् स्वशिब्बीरात् गीतवादित्रनिःश्वनेः ब्रह्मघोषेण च मुहुः पठद्विर्ब्रह्मवादिभिः स्वर्णकक्षपताकाभिर्हेमेश्चित्रध्वजैरथैः सदस्वैरुक्मसन्नाहिर्भटैपुरटवर्मभिः श्रेणीभिर्वारमुख्याभिर्भित्यैश्चैव पदानुगेः पारमेष्ठ्यान्युपादाय पण्यान्युच्च वचानि च पादयोर्न्यपतत्प्रेम्णा प्रक्लिन्नाभ्युदये क्षण पादुकेऽन्यस्य पुरतः प्राञ्जलिर्बाष्पलोचनः तमाश्लिष्य चिरं दोर्भ्यां स्नापयन्नेत्रचेर्जलेः रामो लक्ष्मणसीताभ्यां विप्रेभ्यो येर्हसत्तमाः तेभ्यः स्वयं नमश्चक्रे प्रजाभिश्च नमस्कृतः धुवन्त उत्तरासङ्गान् पतिं वीक्ष्य चिरागतम् उत्तरः कोसलामाल्यः किरन्तो निन्नृतुर्मुदा पादुके भरतो गृह्णाच्चामरभ्यज्जनोत्तमे विभीषणः सुसुग्रीवः श्वेतछत्रं मरुत्सुतः धनुर्निसङ्गा शत्रुघ्नः सीतातीर्थकमण्डलुम् अबिभ्रदङ्गदं खड्गं हेमं चर्मक्षराण्यप पुष्करस्थोऽन्वितः स्त्रीभिः स्तूयमानश्च वन्दिभिः विरेजे भगवान् राजन् ग्रहश्चन्द्र इवोदितः भ्रातृभिर्नन्दति हि सोऽपि सोत्सवां प्राविशत्पुरे प्रविश्य राजभवनं गुरुपत्नेः स्वमातरं गुरुन् व्ययस्ववरजान् पूजितः प्रत्यपूजयत् वैदेही लक्ष्मणश्चैव यथावत् समुपेयतुः पुत्रान् स्वमातरस्तास्तु प्राणास्तन्व इवोत्थिताः आरोप्याङ्के विभिश्चन्त बाष्पोर्घैर्विजयुश्रु च जटा निर्मुच्य विधिवत् कुलवृद्धे समं गुरुः अभ्यसिञ्चत् यथैवेन्द्रं चतुःसिन्धुजलादिभिः एमं कृतशिरस्नानः सुवासस्त्रव्यलङ्कृतः स्वलङ्कृते सुवासोभिर्भ्रातिर्भिर्भायया बभौ अग्रहीदासनं भ्रात्रा प्रणिपत्य प्रसादितः प्रजाः स्वधर्मनिरता वर्णाश्रमगुणान्विताः जुगोपपितृवद्रामो मेनिरे पितरं च तं त्रेतायं वर्तमानायां कालः कृतसमोऽभवत् रामे राजनि धर्मज्ञे सर्वभूतसुखावहे वनानि नद्यो गिरयो वर्षाणि द्वीपसिन्धवः सर्वे कामदुघा आसन् प्रजानं भरतर्षभ नाधिव्याधिजरालग्न्या निदुःखशोकभयक्लमाः मृत्युश्चानिच्छतां नासीत् रामे राजन्यधोक्षजे एकपत्नीव्रतधरो राजर्षिचरितः शुचिः स्वधर्मं गृहमेधीयं शिक्षयन् स्वयमाचरत् प्रेम्णानुवृत्त्या शीलेन प्रश्रया वनता सते धिया ह्रिया च भावज्ञा भर्तो सीता हरन्मनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे रामचरिते दशमोऽध्यायः।
अथैकादशोऽध्यायः श्रीशुक उवाच भगवादात्मनात्मानं राम उत्तमकल्पके सर्वदेवमयं देवं ईज आचार्यवान्मखे होत्रे ददाद दिशं प्राचीं ब्रह्मणे दक्षिणां प्रभो अध्वर्यवे प्रतीचीं च उदीचीं सामगायसः आचार्याय ददौ शेषां यावति भुस्तदन्तरा मन्यमाना इदं कृत्स्नं ब्राह्मणो हर्ति निःस्पृह इत्ययं तदलङ्कार वासोभ्यामवशेषितः तथा राज्ञपि वेदैः सौमङ्गल्यावशेषिता ते तु ब्रह्मण्यदेवस्य वात्सल्यं वीक्ष्य संस्तुतं प्रीतः क्लिन्नधियस्तस्मै प्रत्यर्प्येदं बभाषिरे अप्रत्तं नस्त्वया किं नु भगवन् भुवनेश्वर यन्नोऽन्तर्हृदयं शिष्य तमोहंसेश्वरोचिषा नमो ब्रह्मण्यदेवाय रामाय कुण्ठमेधसे उत्तमश्लोकधुर्याय न्यस्तदण्डार्पिताङ्घ्रये कदाचिल्लोकजिज्ञासुर्गूढो रात्र्यामलक्षितः चरन् वाचो शृणुद्राम भार्यामुद्दिश्य कस्यचेत् नाहं बिभर्मि त्वां दृष्टाम् अशतीं परवेश्मगाम् स्त्रीलोभे बिभ्रियात् सीतां रामो नाहं भजे पुनः इति लोकाद् बहुमुखात् दुराराध्यादसंविदः पत्याभीतेन सा त्यक्ता प्राप्ता प्राचेतसाश्रमम् अन्तर्वत्न्या गते काले यमो सा सुसुवेश्रुतो कुशोलव इति ख्यातो तयोश्चक्रे क्रियामुनिः अङ्गदश्चित्रकेतुश्च लक्ष्मणस्यात्मजौ स्मृतौ तक्षः पुष्कल इत्यास्तां भरतस्य महीपते सुबाहुः श्रुतसेनश्च शत्रुघ्नस्य बभूवतुः गन्धर्वान् कोटिशो जघ्ने भरतो विजये दिशां तदीयं धनमानीय सर्वं राज्ञे न्यवेदयत् शत्रुघ्नश्च मधोपुत्रं लवणं नाम राक्षसं हत्वा मधुवने चक्रे मथुरां नाम वैपुरीं मुनो निक्षिप्यतनयो सीता भर्त्रा विवासिता ध्यायन्ति रामचरणो विवरं प्रविवेशः तच्छ्रुत्वा भगवान् रामो रुन्धन्नपि धिया शुचः स्मरन् तस्या गुणास्तांस्तान् नाशक्नोदरोद्धुमीश्वरः स्त्रीपुन् प्रसङ्ग एतादृक् सर्वत्र समावह अपीश्वराणां किमुत ग्राम्यस्य गृहचेतसः तत ऊर्ध्वं ब्रह्मचर्यं धारयन्न जुहोत्प्रभो त्रयोदशाब्दसाहस्रम् अग्निहोत्रमखण्डितं स्मरतां हृदि विन्यस्य विद्धं दण्डककण्टकेः स्वपादपल्लवं राम आत्मज्योतिरगात्ततः नेयं यशो रघुपतेः सुरयाञ्च यात्त लीलातनोरधिकसाम्यविमुक्तधाम्नः रक्षो वधो जलधिबन्धनमस्त्रपूगेः किं तस्य शत्रुहनने कपय सहाय यस्यामलं नृपसतः सुयशोऽधुनापि गायन्त्यघग्नमृषयो दिगिभेन्द्रपट्टं तं नाकपालवसुपालकिरीटजुष्ट पादाम्बुजं रघुपतिं शरणं प्रपद्ये स यः स्पृष्टोऽभिदृष्टो वा संविष्टो नुगतोऽपि वा कौसलास्ते ययोस्थानं यत्र गच्छन्ति योगिनः पुरुषो रामचरितं श्रवणैरुपधारयन् आनिश्यञ्च परो राजन् कर्मबन्धैर्विमुच्यते राजोवाच कथं स भगवान् रामो भ्रातृन् वा स्वयमात्मनः तस्मिन् वा तेन्व वर्तन्त
प्रजा कौराश्च ईश्वरे।